Hare Krishna. Lajita Mataji, am I audible? Hare Krishna. Hare Krishna, she is audible. Hare Krishna, Prabhuji. Hare Krishna, dear devotees. I welcome you all on behalf of ISKCON Mangaluru to this Bhagavad Gita Shloka reciting program of chanting the entire 700 shlokas on this auspicious day of Ekadashi with the association of devotees. Today's Ekadashi is called Papamochini Ekadashi, which helps in getting rid of all sins. It's very auspicious to chant this Bhagavad Gita with the association of devotees. I request all the devotees who are reciting to rename their names with the chapter numbers and raise their hands so that it becomes easy for us to identify and unmute you. I request devotees to stay muted while others are reciting, and at the end of each chapter, you can unmute and let us all chant Hare Krishna Mahamantra twice. Now I'll start with Mangalacharan. Hare Krishna. Prabhuji, can you please make Lajita Mataji as the co-host so that she can share the screen? Amrita Mataji also. What is Lajita Mataji and Amrita Mataji. Lajita Mataji has raised the hands. You can make her co-host. And Amrita Mataji also. Amrut? Yes, I made. Thank you, Prabhuji. Thank you, Thank you, Mataji. Prabhuji. Thank you. Thank you. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimirandasya Jnananjalashalakaya Chakshur Unmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobishtam Stapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guruhi Shri Yuta Padakamalam Shri Guru Vaishnavamscha Shri Rupam Sagrajatam Sadhunaralitananvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sagana Lalita Shri Vishakhanvitamsha He Krishna Karuna Sindhu Dinabandho Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanu Sute Devi Pranamami Hari Priye Vancha Kalpatarubhyascha Krupa Sindhubhya eva cha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha Nama Om Vishnupadaya Krishna Prestaya Bhutale Srimate Bhaktivedanta Swaminiti Namine Namaste Saraswati Deve Gauravani Pracharini Nirvishesha Shunyavadi Pashyatya Deshatarini Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadara Shri Vasadi Gaurava Vrinda Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna. I request Lajita Mataji and Gita Mahatmya. Rupa Reddy Mataji, can you please unmute? Rupa Reddy Mataji, can you please Gita Mahatmya?
Hare Krishna Mataji. Am I audible, Mataji? Yeah, you are audible, Mataji. Hare Krishna. Hare- It's visible, Can you ma'am. see? Screen is You visible. can zoom it a Maha. bit if possible, Mataji. Is it possible to zoom little? No, I think it goes. It's okay. I think they can only zoom and see. You can see, right, Rupa Mataji? I'm not able to zoom it, Mataji. That's okay. I can read. I can. Okay. Can I start, Mataji? Yeah, please. Hare Krishna. Gita Mahatma Gita Shastramidam Punyam Yah Patet Prayatah Puman Vishnu Padam Avapti Bhaya Shoka Divarjitah. One who, with a regulated mind, recites with devotion this Bhagavad Gita scripture, which is the best of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Sri Vishnu, which is always free from the mundane qualities based on fear and lamentation. Gita ध्यायनशीलस्य प्राणायाम परस्य च नैव सन्ति हि पापानि sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Malanirmohan pumsam jalasnanam dine dine sakrit geetamrita snanam samsara malanashanam. May cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the of material life is altogether vanquished. Gita Sugita Kartavya Kim Mannaihi Shastravistaraihi Ya Swayam Gita is spoken by the Supreme Personality of Godhead. One need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all Vedic literatures. This is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnurvaktra vinisritam Gita gangodakam waters of the Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of Lord Sri Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of the birth and death is terminated. Sarvopanishado gavo dogdha gopa Partho vatsa sudhir bhokta duktham gitamritam mahat. All the Upanishads are like a cow, and the milker cow is Lord Shri Krishna. The beautiful nectar of the Gita is the milk, and the fortunate devotees of fine intellect are the drinkers and enjoyers of that milk. Ekam Shastram Devaki Putra Geetam, Eko Devo Devaki Putra Eva, Eko Mantrastasya Namani Yani, Karmikam Tasya Devasya Seva.
There need be only one holy scripture, the divine Gita, sung by Lord Shri Krishna. Only one worshipable Lord, Lord Shri Krishna. Only one mantra, His holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, devotional service and supreme worshipable Lord Shri Krishna. Hare Krishna. Thank you, Mataji. Lakshmi Mataji, can you recite first chapter, please? Can you raise your hand so that we can unmute you? Hare Krishna. Lakshmi Bolipalli Mataji. Is it iPhone Lakshmi? Yeah, Is the yeah, same yeah, Lakshmi Mataji? yeah, yeah, Mataji. Please. Hare Krishna, Mataji. Hare Krishna. Shall I start, Mataji? Please, please. Yeah. Om Sri Paramatmane Namaha. Atha Pradhamodhyayah. Arjuna Vishada Yogaha. Dhritarashtra Uvacha. Dharmakshetre Kurukshetre Samaveta Yuyutsavaha. Mamakah Pandavaschaiva Kimakurvata Sanjaya. Sanjaya Uvacha. दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्या महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र सूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च सैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तान्निबोधा द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मथर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागामवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च पणवानाकगोमुखा सहसैवाभ्यहन्यन्ता सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवाः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मुतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषामणिपुष्पकौ कास्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वसः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान् दद्मः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्ता राष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमहामहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता
यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागता धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारता सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यत् स्थितान् पार्था पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निधमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णा युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तान् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमवितीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशवा न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहः मातुला स्वसुराः पौत्राः स्याला सम्बन्धिनस्तथा एतान्नाहन्तुमिच्छामि ज्ञतोऽपि मधुसूदना अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते निहत्या धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेधस्मात् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधवा यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं नाज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दना कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युता अधर्माभिभवत् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदगक्रिया दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वता उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दना नरके नियतं वासो भवतीत्यानुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यासुखलोभेन हन्तुं स्वजनमुद्यता यदि मामप्रतीकारम् असस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। संजय उवाच एवमुक्तार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे कृष्ण माताजी। Hare Krishna, Hare Krishna, Hare Krishna. हरे कृष्ण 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 Prabhuji, can हरे you please हरे। unmute all?
Hare Krishna, Hare Hare, Krishna, Krishna Hare Hare Hare, Hare Ram, Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Krishna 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 Hare Hare. Hare Ram, Ram Ram, Ram Hare Hare. Krishna Hare Krishna, Krishna Krishna Hare Hare. Kumuda Mataji, can you please unmute? Chapter 2, Kumuda Mataji. हरे कृष्ण माताजी, दंडवत प्रणाम। Hare Krishna, Dhanavad Pranam Mataji. ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। संजय उवाच अन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषिदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकशमलम् इदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरम् अर्जुन। क्लैब्यं मास्मागमः पार्थ नैतत्त्वयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्मम् अहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हार्वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भिक्षम् अपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विघ्नकतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामः तेव स्थिता प्रमुखे धार्तराष्ट्रः। कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणम् इन्द्रियाणाम्। अवाप्तभूमावसपत्नमृद्धं राज्यं सुराणाम् अपि चाधिपत्यम्। संजय उवाच एवम् उक्त्वा ऋषिकेशः गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तम् उवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्तम् इदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूश्च तानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः तथैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः आगमपायिनो नित्यः तांसि तिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टान्तः
त्वनयोस्तत्त्वदर्शिभिः अविनाशे तु तद्विद्भिः येन सर्वम् इदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यस्तैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अतो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं न्ययेनम् अजमव्ययम् कथं स पुरुषः पार्थ तं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकाः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयम् अदायोऽयम् अक्लेद्यो शोष्य एव च नित्य सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयं युज्यते तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैन्यमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्मम् अपि चावेक्ष्य न विकम्पितुम् अर्हसि धर्माद् वियुद्धा श्रेयान् अन्यक्षत्रियस्य न विद्यते यत्रेच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम् अथ चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मकीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भावितस्य कीर्तिं मरणादतिरिच्यते भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्य वादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गः जित्वा वा भोक्ष्यसि महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभलाभौ जयाजयौ ततो युद्धाय युज्यस्व
नैवं पापम् अवाप्स्यसि। ईशा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन। बहुशाखायनन्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचां प्रवदन्त्या विपश्चितः। वेदवादरता पार्थ नान्यदस्तीति वादिनाः। कामात्मना स्वर्गपराः जन्म कर्म फलप्रदां। क्रिया विशेष बहुलां भोगैश्वर्यं गतिं प्रति। भोगैश्वर्यं प्रसक्तानां तया परतचेतसां। व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्य सिद्ध्यौ समो भूत्वा समत्वं योग उच्यते। दूरेणं यवरः कर्म बुद्धियोगात् धनञ्जय। बुद्धो शरणमन्विच्छ कृपणा फलहेतवः। बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते। तस्माद् योगाय युज्यस्व योगकर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्ध विनिर्मुक्तः पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति। तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुतिभिः प्रतिपन्ना ते यदा स्थास्यति निश्चला। समाधावचला बुद्धिः तदा योगम् अवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषाः समाधिस्थस्य केशव। स्थितधि किं प्रभाषेत किम् आसीत व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञश्च दोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। सर्वत्रानभिस्नेहः ततः प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टिः तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो यपि कौन्तेय पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि हरतिं प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्परः। वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता।
ध्यायतो विषयान् पुंसः सङ्गस्तेषोपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषयुक्तेन स्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना न च भावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां तन्मनो नो विधीयते तदस्य हरति प्रज्ञः वायुर्नावम् इवाम्बसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्या जागर्ति संयमी यस्य जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामाय प्रविशन्ति सर्वे च शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमान् चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तम् अधिगच्छति एषा ब्राह्मी स्थिते पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम Can you please unmute राम Prabhuji? राम हरे Krishna Hare Krishna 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 Hare Hare Rama Rama Hare Hare Rama Hare Rama Hare Krishna Hare Krishna. Geeta Mataji, can you please raise your hand and unmute? Geeta Prema Mataji. Hare Krishna. अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरः प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणमनारम्भां नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठस्य कर्म कृते कार्यते हवशः कर्म सर्वप्रकृतिजैर्गुणे कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा विद्यश्चारस उच्यते यस्तेन्द्रियाणि मनसा नियम्य रवतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्ध्येत कर्मणः
यज्ञातात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थ कर्म कौन्तेय मुक्तसङ्गसमाचर सह यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वं येष प्रोतिष्ठ कामुदक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेय परममाप्सत इष्टान् भोगान् हिमो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायेभ्यः यो भुङ्क्ते तेन एव सः यज्ञशिष्ट्वासिनः सन्तः मुष्यन्ते सर्वकिल्बिषै भुञ्जन्ते ते त्वगं पापाः ये पचन्त्यात्मकारणात् अन्नाद् भवति भूतानि पर्जन्यादन्न संभवः यज्ञाद् भवति पर्जन्या यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हया अगायुरिन्द्रिया रामः मोघः पार्थ स जीवति यस्तात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्यै आत्मना तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः नाकृते नेह कश्चन न जास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्त सततं कार्यं कर्म समाचर अशक्तो ह्यचरन् कर्म परमाप्नोति पौरुषः कर्मण्यैव हि संसिद्धिम् आस्तिका जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चनः नानवाप्तमवाप्तव्यं वर्तहेव च कर्मणि यदि हयं न्यवर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उस्सीदेयुर्मे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यानिनां प्रजाः शक्तकर्मण्य विद्वांसः युधा कुर्वन्ति भारत कुर्वद्विद्वादः सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषये सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् महि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा यद्युज्यस्व विगतज्वरः ये मे मतविदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो मनसूयन्तामुष्यन्ते तेषु कर्मभिः ये त्वद्गभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढस्तान् विद्धि नष्टान् न चेतसः सदृशं चेष्टते स्वस्या प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्न वशमागस्ते तौ हस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेया परधर्मो भयावः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पौरुषः अन्निश्चनपि वाग्नेया बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषा रजो गुणसमुद्भवः महाशनो महापाप्ना विद्येहामिह वैरिणम्
धूमेन व्रीहते वह्नि यथा दर्शो मलेन च यदोद्बलेन वृत्तो गर्भ तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पोरेण नलेन च इन्द्रियाणि मनोबुद्धि अस्याधिष्ठानमुच्यते एतै विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्याद्यौ नियम्य भरतवर्षभ पाप्नाहं रजहीहेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परण्याहु इन्द्रियैभ्यः परं मनः मनसस्तु परा बुद्धि यो बुद्धे परतस्तु सः एव बुद्धे परं बुद्ध्वा संस्थाभ्यात्मानमात्मना न हि शत्रुमहाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्ण हरे कृष्ण राम राम हरे राम हरे राम राम हरे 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 कृष्ण कृष्ण हरे हरे राम राम हरे राम राम हरे हरे राम हरे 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 Hare Krishna. Nalini Mohan Mataji, Chapter 4. Can you please unmute? Nalini Mohan Mataji. Hare Krishna. Nalini Mohan Mataji, can you please raise your hand? Chapter 4. Hare Krishna Mataji. Hare Krishna Mataji. Can you please recite? Okay Mataji. Hare Krishna. Om Shri Paramatmane Namaha. Atah Divya Jnana Nama Chaturdhadhyayah. Shri Bhagavan Uvacha. Imam Vivasvate Jnanam. Sorry Mataji. Hare Krishna. Imam Vivasvate Yogam Proktavanaham Avyayam. Vivasman Vanave Praha Manurikshvakave Bravit. Mataji, is it audible? Hare Krishna Mataji, is it audible Mataji? Yes, Mataji, please go on. Imam parampara praptam imam rajarshayo viduhu sakale neha mahata yogo nashta parantapa sa evayam maya tedya yoga prokta puratanaha bhaktosi me sakha cheti rahasyam hetaduttamam Arjuna uvacha aparam bhavato janma param janma vivasvataha kathametad vijaniyam tvamadau proktavaniti Shri Bhagavan Uvacha Bahuni me vyatitani Janmani tava charjuna Tanyaham veda sarvani Natvam veta parantapa Ajopi sanna vyayatma Bhutanamishwaropi san Prakrutim svamadishtaya Sambhavamyatma mayaya Yada yada hi dharmasya glanirбhavati bharata abhyutthanamαδharmasya tadatmanam srujamyaham paritranaya sadhunam vinashaya cha dushkrutam dharma samsthapanarthaya sambhavami yuge yuge janma karma cha me divyam evam yo veti tatvatah tyaktva deham punarjanma naiti mameti surjuna वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वसः काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते
एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः स बुद्धिमान् मानुष्येषु स युक्तकृत्स्न कर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तामहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसंज्ञस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मात्मनं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्म वै तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति सर्वानिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञ वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानानस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यात्मन्यतो मयि अपि चेदसि सा पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणादि गच्छति अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयन् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्संज्ञानासीनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थाध्यायः हरे कृष्ण माता हरे कृष्ण हरे कृष्ण कृष्ण राम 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 हरे हरे राम राम हरे राम कृष्ण हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे हरे राम कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे राम राम हरे हरे राम
Hare Krishna, chapter 5. Hare Krishna, chapter 5, Kasturi Bai Mataji. कस्तूरी माता जी Kasturi हरे Mataji. कृष्ण माता जी Please unmute Mataji. You are muted. Kasturi Bai Mataji, please unmute. Prabhuji, can you unmute her, please? Hare Krishna. Please go ahead, Mataji. ओके माता जी श्री कृष्ण हरे कृष्ण माता जी श्री कृष्ण परब्रह्मणे नमः अथ पंचमोऽध्यायः कर्म संन्यास योगः अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यास कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काञ्चति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यः साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्वन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्निशन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्तात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा संन्यास्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तो प्रवर्तते न दत्ते कासचित्तापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नासितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनिचैव स्वपाके च पण्डिताः समदर्शिनः इहैव तैर्जितः सर्गः येषां सम्ये स्थितं मनः निर्दोषं हिं समं ब्रह्म तस्मात् ब्रह्माणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः
ब्रह्मैश्वर्षेष्वसक्तात्मा विन्दत्तात्मनि यः सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते अद्वन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्राक्शरीरविमोचनात् कामक्रोधोद्भवं वेगं संयुक्तः स सुखी नरः योऽन्तः सुखो अन्तरारामः तदान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैता यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चतुश्चैवान्तरे भ्रुवोः प्राणापानौ समं कृत्वा नास्याभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगते च भयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे हरे कृष्ण कृष्ण हरे कृष्ण Hare हरे Hare हरे राम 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 हरे हरे Hare Krishna Hare Krishna Krishna Hare Hare हरे राम हरे हरे Rama Hare Krishna. Chapter 6. Manjula Mataji, can you please unmute? Hare Krishna. Chapter 6. Manjula Mataji. Manjula Gopalaya Mataji. हरे कृष्ण माताजी। Hare Krishna Mataji, can you please read? हाँ, ओम श्री कृष्ण परब्रह्मणे नमः। अथ षष्ठोऽध्यायः ध्यानयोगः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निराग्निर्न च क्रियाः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न सन्न्यासस्त संकल्पो योगी भवति कश्चन आरोरुक्षोमो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिने इन्द्रियार्थेषु न कर्म स्वनुसज्जते सर्वसंकल्प सन्न्यासी योगारूढस्तदोच्यते उद्धरेतात्मनात्मानम् अनात्मम् अवसादये आत्मैव आत्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनात् आत्मनस्तु शत्रुत्वे वर्तेत आत्मैव शत्रुवत् जितात्मना प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगिः समालोष्टाश्मकाञ्चना मात्रायुदासीना मध्यस्त्वद्वेष्य बन्धुषु सदोष्वपि च पापेषु समबुद्धि विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यत चित्तात्मा निराशिर परिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरामासनमात्मनः
नात्युच्चित्रं नाति नीचं चैलाजिन कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यथा चित्तेन्द्रियक्रियः उपविश्यासने युज्यन्त्या योगमात्मा विशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्चनवलोकयन् प्रशान्तात्मविगतभिः ब्रह्मचारी व्रते स्थितः मनसंयम युक्तः युञ्जन्नेव सदात्मनं योगी नियता मानसः शान्तिनिर्वाण परमं मत्संस्थामहधिगच्छति नान्यस्तस्तु योगस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनैवावतिष्ठते निःस्पृहा सर्वकामेभ्यो युक्ता हित्युच्यते सदा तदा यथा दीपो निवातस्तु नेङ्गन्ते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जन्तो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मति तुष्यति सुखम् आत्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियहं व्यक्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्युद्दुःखसंयोगं वियोगं योगसंज्ञितं स निश्चयन् योक्तव्यो योगनिर्विण्णचेतसः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीताय आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमत्येतत् आत्मन्नेव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतामकल्मषं युञ्जन्नेवं सदात्मानं योगिं विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतसमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वर्थमर्थमानोऽपि स योगी मयि वर्तते आत्मोपमेयं सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वयं प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरं चञ्चलं हि मनः कृष्ण प्रमति बलवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तो कौन्तेय वैराग्येण च गृह्यते असंशयात्मानं योगो दुष्पापम् इति मे मतिः वश्यत् आत्मना तु यतता शक्तो अवाप्तुमुपायतः अर्जुन उवाच आयति श्रद्धयोपेतो योगचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्न ब्रविमः नश्यति अप्रतिष्ठो महाबाहो
विमूढो ब्रह्मण पतिः एतन्मे संशयं कृष्ण चेतो महस्य शेषतः त्वदन्य संशयस्तस्य चेत्ता न उपपद्यते श्रीभगवानुवाच पार्थ नैवेहं नामुत्रा विनाशस्तस्य विद्यते न हि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतं गेहे योगो भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्मयादिदृशं तत्रं तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्ध्वो पुरुनन्दनः पूर्वाभ्यासेन तेनैव यते हवशोऽपि सः जिज्ञासुरपि योगस्य शब्दा ब्रह्मति वर्तते प्रयत्नदत्यमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परं गतिं तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मेभ्यश्चाधिको योगी तस्मद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यान योगो नाम षष्ठोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण हरे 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 राम हरे राम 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 हरे राम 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 हरे हरे राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण राम हरे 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 राम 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 हरे हरे कृष्ण हरे हरे राम हरे राम कृष्ण राम हरे हरे Krishna. Sunita Mataji, Chapter 7. Sunita Mataji, can you please recite? Sunita Raghavendra. हरे कृष्ण माताजी Hare Krishna. ऑडिबल Yeah, you're audible, Mataji. Please. हरे कृष्ण राम राम ॐ परमात्मने नमः अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्यासक्ता मनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यामवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरपो अनलो वायुः खं मनो बुद्धिरेव च अहङ्कारा इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयामितस्मन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणावः इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं दृशो पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं
कामरोगाविवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा। ये चैव सात्विका भावः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावै येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी ममा माया दुरत्यया मामेवाये प्रपद्यन्ते मायमेतां तरन्ति ते। न मां दुष्कृतिनो मूढः प्रपद्यन्ते नराधमः मया यापहृता ज्ञान आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा। तेषां ज्ञानिनित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थिता स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवताः तन्तं नियममावस्थाय प्रकृत्या नियताः स्वया। यो यो यां यां तनुं भक्तः श्रद्धया चीतुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तः तस्याराधनमिहते लभते च ततः कामान् मयैव विहितान् हितान्। अन्तवत्तोपलं तेषां तद्भवत्यल्पमेधसां देवान् देवयतो यान्ति मद्भक्त्या यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो मम व्यायमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छा द्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम्। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे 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 राम हरे राम हरे राम हरे राम हरे राम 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 हरे कृष्णा हरे कृष्ण कृष्ण हरे
Hare Krishna, chapter 8. Kalpana Mataji. Kalpana Patil. Hare Krishna Mataji. Hare Am I Krishna. audible? Hare Krishna. Dhanyawad. Can you please read? Om Shri Paramatma. You're not audible, Mataji. Can you please read it louder? Hare Krishna. Now Yeah. I'm audible? Yeah, little bit more. Okay. Om Shri Paramatmane Namaha. Atha Astodhyayah Akshar Brahma Yogaha. Arjuna Vacha Kim Tat Brahma Kim Adhyatma Kim Karma Purushottama Adhibhutam Cha Kima Proktam Adhidevam Kima Uchyate Adhiyagyaha Katham Potra Dehe Asmin Madhusudan Pranaya Kale Cha Katham Geyosi Yagyesi Niyata Atmabhiya Shri Bhagavan Vacha Aksharam Brahma Paramam Svabhavaha Adhyatmam Uchyate Bhuta Bhava Udbhava Karaha Visarga Karma Samgitaha Adhibhutama Bhava Purushadit Devatama Adhiyegyo Hamevatra Deha Deha Brutam Vara Antakale cha mameva smaran muktva kalevaram yah prayati samadbhavam yati nasatyatra sanshaya yayam vapi smaran bhavam tyatyajante kalevaram tam tameveti kaunteya sadata tadbhava bhavitah तस्मात् सर्वेषु कालेषु मामनुस्मर युध्यय च मया प्रीतं नो बुद्धिमामेवस्य संशयः अभ्यासयोगयुक्तेन चेतसा न अन्यगामिना परमम् पुरुषं दिव्यं याति पार्थानु चिन्तनीयम् कवि पुराणं शासितारमोर्वीणायं समनुरद्य सर्वस्य दातारमचन्तरूप मादित्यवतमसा वर्षात् प्रलय काले मनसा चलेन भक्त्या युक्तो योगबलेन चैव ध्रुवो मध्ये प्राणमावेश सम्यक् संतं परं पुरुषं प्रेति दिव्यम् यदक्षरं वेदवितो वदन्ति विशन्ति यत्तत्त्वतो यद्यत्तयो वीतरागाः यदिच्छन्तब्रह्मचर्यचरन्ति तते पदं संग्रेण प्रवक्ष्ये सर्वदाराणि संयम्य मनोहरिरत्य च बुद्धिनादाय आत्मनः प्राणोऽस्ति योगकारणम् अनन्यचेता सततं तु मां स्मरन्ति नित्यशः तस्यां सुलभ प्रार्थनित्ययुक्तस्य योगिनः हरे कृष्ण ओम अत्यकाक्षरं ब्रह्म व्ययारण्माननुसरं यः प्रयाति त्यजदेहं स याति परमां गतिम् Hare Krishna Mataji, can you please read little louder? People are not able to hear you. अनन्यचेता सततं यो मां स्मरन्ति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नापनुवन्ति महात्मानः सम्मसिद्धं परमागताः आब्रह्मा भुवना लोका पुनर्वर्तिनार्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यन्तं यः ब्रह्मणो विदु
रात्रिं युज्य सहस्रातां ते अहोरात्रविदो जनाः अव्यक्तादव्यक्तस्य सर्वा प्रभवन्यन्तरागमे या रात्रागमे प्रलीयन्ते तत्रैवायत्तः सव्यके भूतग्रामास एवं भूत्वा भूत्वा प्रलीयते रात्रामगमेश पार्थ प्रभवत्यः रागमे परस्तामातु भावोऽन्यो अव्यक्तो व्यक्तांस्तनातनः यः स सर्वेषु भूतेषु नश्यन्तेषु न विनश्यति अव्यक्तोऽक्षर युक्तस्मतामाहु परमां गतिं यं प्राप्य न वितन्ते तद्मान परमं मम पुरुषः स परः पार्थ भक्त्या लभयन् सन्नन्यया यस्यान्तः स्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्ति मामावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिरः शुक्ल श्रामासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्ण श्रावणमासा दक्षिणायनं तत्र चान्द्रेमशं ज्योति योगी प्राप्य निवर्तते शुक्लपुष्णे गतिरेते जगत शाश्वते मते एकया यात्यना अवृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जान योगी मृहति कश्चन तस्मात् तस्वशे कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत्पूर्णफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपेति चाद्यम् तत्सति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्या योग शास्त्रे श्रीकृष्ण संवादे अक्षरा ब्रह्म योग नामे अष्टमोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्ण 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 राम राम हरे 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 राम कृष्ण हरे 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 राम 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 हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे कृष्ण राम राम हरे राम हरे हरे राम हरे हरे राम हरे Hare Krishna. Chapter 9. Ami Desai. Chapter 9. Ami Desai. Can you please unmute? जय श्री कृष्ण। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमन्तर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धानः पुरुषा धर्मशास्त्र परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि
कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वरम् मोगाशामोगकर्माणो मोगज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञश्च स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाच्यम् अहमग्निरहं पुतम् पिताहमस्य जगतौ माता दाता पितामहः वैद्यं पवित्रमोङ्कार वृक्षाम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययम् तपाम्यहमहं वर्षन् निकृणामृत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैवेद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनोप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्या देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तश्च्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मर्त्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपर्युतम् अश्नामि प्रयतात्मनः यत् करोषि यत् स्नासि यच्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि
समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदराचारो भजते मामनन्यपा साधुरेव समन्तव्यः सम्यक् व्यवसितो गिषः क्षिप्रं भवति धर्मात्मा सस्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणः पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तेवम् आत्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। ॐ श्री हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 कृष्ण हरे कृष्ण हरे हरे राम राम हरे राम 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 हरे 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 राम हरे हरे राम राम हरे राम हरे Hare Krishna. 10th chapter, Shobha Neginal Mataji. Hare Krishna. Can you please unmute? Shobha Mataji. Hare Krishna, 10th chapter. हरे कृष्णा मैडम Hare Krishna. स्टार्ट मैडम हरे कृष्ण माता जी Hare Krishna. अथ दशमोऽध्यायः विभूतियोगः श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिर्तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमां प्रजाः एतां विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते
तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् अधिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान दानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तमा भूतभावन भूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषेण दिव्याहात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याहात्मविभूतयः प्रधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यान्नमहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसाम् वसूनां पावकश्चास्मि मेरुः शिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मैकमक्षरम् यज्ञानां जनानां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणाम् अर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं झषाणां मकरश्चास्मि
स्रोतसामस्मि जाह्नवी सर्गाणाम् आदिरन्तश्च मध्यं चैवाहमर्जुन आध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतोमुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक् नारीणां स्मृतिर्मेधा धृतिक्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपा एष उद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम 10मोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे राम हरे हरे राम हरे राम हरे हरे राम हरे राम हरे राम राम हरे राम हरे राम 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 हरे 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 कृष्ण। अथ एकदशोऽध्यायः विश्वरूपदर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्जितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया तत्त्वतः कमलपत्राक्षा महात्म्यामपि चाव्ययम् एवमेताद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मनस्ये यदि तच्चक्यं मया द्रष्टुम् इति प्रभो योगेश्वर ततो मे त्वं दर्शयामात्मनाम् अव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शताशोता सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि कृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहुन्या दृष्ट्वा पूर्वाणि
पश्यश्चात्यनिबाधता इहैकस्तं जगत्कृस्तं पश्यद्या सचराचरं मम देहे गुडाकेशा यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोऽध्यायतयुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्या सहस्रस्य भवेद्युगपदुद्धिता यतिभा सदृशी सा स्यात् भास्यस्य सा महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तम् अनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः सा विस्मयाविष्टो दृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवान् तव देहदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनास्थं ऋषींश्च सर्वानूरुगांश्च दिव्यान् अनेकबाहु उदरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं च कृणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलर्का द्युतिम् अप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निदानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यन्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्यो इरिदम् अन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वा दुत्तं रूपमुग्रं तवेदं लोकत्रयं प्रव्यतितं महात्मान् अमीहि त्वं सुरसङ्गा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति तुक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेशिनौ मरुतशोष्माकाश्च गन्धर्वयक्षा सुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बाहुबाहुरुपादं बहूदरं बहुदंष्ट्राकराळं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्यक्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निपाने दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा अमी च त्वं धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणासूतपुत्रास्तथासौ सहस्माद्येतपि योधमुखैः वक्त्राणि त्वे त्वरमाणा विशन्ति
दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशानन्तारेषु सन्दृश्यन्ते चूर्णतै उत्तमाङ्गैः यथा नदीनां बहवोऽम्बवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समुद्रवेगाः तथैव नाशाः विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीयसे ग्रसमानाः समन्तात् लोकान् समग्रान् वदनैज्ज्वलद्भिः तेजोभिः आपूर्य जगत् समग्रं भासस्तवोग्राः प्रतिपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीदा विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिहं प्रवृत्ता ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मय्येवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतास्त्वं जहिमा व्यतिष्ठा युध्यस्व जेतासि रणे सपत्नान् संजय उवाच एतच्चुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानाः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदम्बितभीताः प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यात् अनुरुज्यते च रक्षांसि भीतानि दृशो द्रवन्ति सर्वे नमस्यन्सि च सिद्धसङ्गाः कस्माच्च तेन नमरेन् महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्ते अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवाः पुरुषः पुराणा त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निवरुणः शशाङ्कः प्रजापतिस्त्वां प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् अथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहास अत्तम् असत्क्रोशी विहारशय्यासनभोजनेषु यको तवा अपि अच्युता तत्समक्षं तत्क्षामहे त्वम् अहम् अप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरुर्गरीयान् न त्वं समोऽस्त्यधिका कुतोऽन्यो लोकत्रये अपि अप्रतिम प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं
प्रसादये त्वं हमीशमीर्यं पितेव पुत्रस्य सखेव सख्युः प्रिया प्रिययार् अर्हसि देव सोढुम् अदृष्टपूर्वं रुचितोऽस्मि दृष्ट्वा भयेन चाप्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वम् अनन्तमाद्यं यन्मे त्वदन्येन दृष्टपूर्वम् न वेद यज्ञ अध्ययने न दानै न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपाः शक्य अहं नृलोके द्रष्टुं त्वदनेन कुरु प्रवीरा मा ते व्यतमा च विमूढभावो दृष्ट्वा रूपं घोरमिदृच् ममेदं व्यपेत विप्रीतमानाः पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य संजय उवाच इत्यार्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयाः आश्वासयामास च भीतमीनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा नादानेन चेज्जया शक्या एवं विदं द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्या अहमेदं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मा कृत् मत्परमः मद्भक्ता संगवर्जितः निवैरः सर्वभूतेषु यस्सा मामेति पाण्डव। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप संदर्शन योगो नाम एकदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे Hare Krishna, 12th chapter 12. Can you please unmute? सुनील गुप्ता प्रभु जी। हरे कृष्णा। हरे कृष्णा माता जी, मैं सुनीला गुप्ता माता जी। हरे कृष्णा। ओम दंडवत प्रणाम माता जी। हरे कृष्णा। ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथ द्वादशोऽध्याय। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वं परि उपासते ये चापि अक्षरं व्यक्तं तेषां के योगवित्तमा मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते। हरे कृष्णा माता जी, मैं दिख रही हूँ? Video, it's not coming properly, Prabhuji. Your voice is heard properly, but video is blurred. Now it is better. But again, it's getting blurred. अर्जुन उवाच एवं सततयुक्ता ये
भक्ता स्वां परि उपासते ये चापि अक्षरं व्यक्तं तेषांगके योगवित्तमा। श्री भगवान उवाच मय्यावेश्ये मनो ये मां नित्ययुक्ता उपासते शरदया पर्योपेतास् ते मैं युक्ततमा मतः। ये तु अक्षरं निर्देश्यम् अव्यक्तं परि उपासते सर्वत्र गम चिन्त्यं च कूटस्थं चलन ध्रुवं संयम इंद्रिये ग्रामं सर्वत्र संबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गति दुर्घन देहे वद वीर वापते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अन्यनेव योगेन मान ध्यानं तु उपासते तेषामहं समुद्धर्ता मृत्यु संसार सागरात् भवामि नाचिरार्थ पार्थ मय्यावेशित चेतसाम् मय्येव मन अधत्स्व मयि बुद्धि निवेश्य निवसिष्यसि मय्येव अत उद्धर्वन् न संशय अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यास योगिन ततो माम इच्छा आप्तुं धनंजय अभ्यासे पे समर्थोसि मत कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेतदप्ये शक्तोसि कर्तुं माध्योगमा आश्रिता सर्वकर्म फल त्यागं ततः कुरु यत् आत्मवान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानत् कर्म फल त्यागात् शान्तिरन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः सम दुख सुख शमी संतुष्टत सततम योगी यत आत्मा दृढ़ निश्चय मय्या अर्पित मनोबुद्धिर यो मद भक्ता सा मैं प्रिया यस्मानो दिस्ते लोको लोकानो दिस्ते च या हर्षमर्ष बेओदेगिर मुक्तो या सच में प्रिया अनपेक्ष शुचि दक्ष उदासीनो गत व्यथा सर्व अरम परित्यागी यो मद भक्ता सा मैं प्रिय यो न रुष्टि न द्वेष्टति जो न रिष्टि न द्वेष्टि न शोचति न कांक्षति शुभ अशुभ परित्यागी भक्ति मान्य सा मैं प्रिय समझ शत्रु चा मित्रे चा तथा मान अपमानियो शीत उष्ण सुख दुखेशु समस्त संग विवर्जिता तुल्य निंदा स्तुतिर्मोनि संतुष्टो येन केन चित अनिकेत स्थिर मतिर भक्ति मान्य प्रियो नरः ये तु धार्म्य अमृतमिदं यथोक्तम परि उपास्ते श्रद्धाना मत परमा भक्तास्तेव ते मैं प्रिये ओम तत्सत इति श्रीमद् भगवद गीतासु उपनिषत्सु ब्रह्म विद्याम योग शास्त्रे श्री कृष्ण अर्जुन संवादे भक्ति योगो नाम द्वादशोऽध्याय। ओम श्री कृष्ण हरे राम हरे राम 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 हरे हरे कृष्ण हरे Hare Krishna, 13th chapter. Sulochana Mataji, can you please unmute? Hare Krishna Mataji. Hare Krishna Mataji, can you please recite? ओम नमो भगवते वासुदेवाय। श्रीमद् भगवद गीता त्रयोदशोऽध्यायः। क्षेत्र क्षेत्रज्ञ विभाग योगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः
क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयो ज्ञानम् एतज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिविविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं संगाश्चेतना धृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वं मदम्बित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चान्यन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदिः अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तनासदुच्यते सर्वतः पाणिपादं तत् सर्वतो शिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं प्रसिष्णु प्रभविष्णु च ज्योतिषामपि च ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थोते हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमाप्नेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्येऽप्येवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातिरन्तरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठं तं परमेश्वरं विनश्यस्त्वविनश्यन्तं यपश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मानमात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि
क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं संस्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः। सर्वं कृष्णार्पणमस्तु। हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे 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 राम हरे राम हरे राम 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 हरे कृष्ण Chapter Hare Krishna. Krishna Kumari Mataji, can you please unmute? Hare Krishna. Krishna Kumari Mataji, 14th chapter. Am I audible? Yeah. You are audible, Mataji. Yeah. But your face is not seen completely. You will have to adjust. Your little more. Yes, Mataji. Hare Krishna. ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानामुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे विनोपजायन्ते प्रलये न व्यधन्ति च मम यो निर्महद्ब्रह्मा तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहि समव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशमनामयं सुखं संगेन बध्नाति ज्ञानसंगेन चानघ रजोरागात्मकं विद्धि तृष्णा संगसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनः सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभियो भूया सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तदा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धिं सत्यमित्युत लोभः प्रवृत्तिरारम्भक
कर्मणामशसस्रुहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्ये प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविधां लोकान् अमलान् प्रतिपद्यते रजसी प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुस् सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् संजयते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसौ भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यथा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यात्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचरा कथं चैतान् स्त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःख सुख स्वस्थस् समलोष्टात्मकाञ्चनः तुल्यप्रिया प्रियो धीरस् तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस् तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते माञ्चयो व्यविचारेण भक्ति योगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे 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 राम कृष्ण हरे हरे राम हरे कृष्णा हरे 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 राम हरे राम हरे कृष्ण। 15th chapter. Usha Kiran Mataji, can you please unmute? Chapter 15. Usha Kiran Mataji. Hare Krishna. Usha Kiran Mataji, can you please unmute? Hare Krishna. Can you please raise your hand? We are not able to see you. Usha Kiran Mataji. Hare Krishna. Is she there, Mataji? Amrita Mataji, can you see her? No, Mataji, I don't think she's here. She's not there.
No. So we give it to anybody else, no? Anybody else would like to recite 15th chapter? Please raise your hand. Hare Krishna. Hare Krishna, Supriya Mataji. I have just Shall I read, ma'am? message. Ha, I think she has joined, Mataji. Okay, okay. Thank you. Usha Kiran Mataji, you have joined? Hare Krishna. Hare Krishna, Usha Kiran Mataji. I think Lajita Mataji, you can read. She's not responding. Thank you, ma'am. Hare Krishna. Shall I share the screen if it is difficult for you? No, I can, ma'am. I can make it. Okay. Thank you, ma'am. अथ पञ्चोदशाध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलाहदाशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि हेस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रस्तुता तस्य शाखा गुणा प्रवृत्ता विषयप्रवाला आदर्शमूला अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदुपलभ्यते नान्तो न चादिं च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवृत्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रस्तुता पुराणी निर्माणमोहाजितसङ्गदोष आध्यात्मनित्या विनिवृत्तकामः द्वन्द्वे विमुक्ता सुखदुःखसञ्जे गच्छन्तमूढा पदमव्ययं तत् न तद्भासयते सूर्य न शशाङ्को न पावक यद्गत्वा न निवृत्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्कामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयत् स्तोत्रं चक्षुषं स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते I think you're muted, Mataji. Can you please unmute? नवस्थितं यतन्तो या कृतात्मानो नैनं पश्यन्त चेतसः यदादित्या गतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधिमामकम् गामाविश्य च भूतानि धारायाम्यहमोजसा उष्णमी औषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वनरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्ता स्फुतिज्ञानमपोहनं च वेदेश्य सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वामिमो पुरुषो लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थक्षर उच्यते उत्तमा पुरुषस्तन्या परमात्मेहुधाहुतः यो लोकोत्रयमाविश्य बिभत्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम्
अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतिता पुरुषोत्तमः यो मामेवम् असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदामुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत। ओम तत्सति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योग प्राप्ति योगः नाम पंचोदशाध्यायः। हरे हरे कृष्ण कृष्ण हरे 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 राम राम हरे हरे राम राम हरे हरे कृष्ण राठी भाई राठी हरे कृष्ण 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 हरे हरे। Hare Krishna, 16th chapter, Lalita Kannan Mataji. Can you please unmute? Lalita Kannan. Yes. Hare Krishna. Hare Krishna. ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुर विभाग योगः। श्री भगवानुवाच अभयं सत्त्व संशुद्धिर् ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्याय आर्जवम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपैशुनम् दया भूतेश लोलुप्त्वं मार्दवं हीरचापलं तेजक्षमा धृतिशौचं अद्रोहो नातिमानिता भवन्ति सम्पतं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पत्ति मोक्षाय निबन्धायासुरिमता माशु च सम्पदं देवीम् अभिजातोऽसि पाण्डव भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च देवो विस्तरश प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माण क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरन् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधपरायणा ईहन्ते कामभोगार्थम् अन्यायेन। You're muted, Mataji. Can you please unmute? Hare Krishna. Can you please unmute and read, Mataji? We can't hear you. Hare Krishna. Lalita Mataji, we can't hear you. Can you please unmute? Amrita Mataji. Yeah. Hare Krishna. Hare Krishna. असौ मया हत शत्रु मनीषे चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानोहिताः अनेकचित् विभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु चौ आत्मसम्भाविता स्तब्धा धनमानमदन्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम्
अहंकारं बलं दर्पं कामं क्रोधं च संसिताः मामा. Hare Krishna, you are again muted, Mataji. Please unmute. Lalita Mataji, please unmute. Hare Krishna. Mataji, we can't hear you. Amrita Mataji, can you please unmute her? अहंकारं बलं दर्पं कामं क्रोधं च संसिताः मामात्म परदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्त्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभ तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमो द्वारैस्त्रिभिर्नरः आचारत्यात्मनक्तेयस्ततो याति परां गतिं यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि. ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर सम्पद्विभागयोगो नाम षोडशोऽध्यायः. सर्वं कृष्णार्पणमस्तु. हरे कृष्ण हरे Hare 17th chapter. Namita Mataji, can you please unmute? हरे कृष्ण माताजी. Hare Krishna. अथ सप्तदशोऽध्यायः श्रद्धात्रय विभागयोगः. अर्जुन उवाच ये शास्त्रविधिमुत्सज्य यजन्ते श्रद्धाय. Hare Krishna Mataji, can you speak little louder? Okay Mataji. Now am I audible Mataji? Is this louder one? Yeah. अर्जुन उवाच ये शास्त्रविधिमुत्सज्य यजन्ते श्रद्धयान्वितः तेषां निष्ठा तु का कृष्ण सत्त्वमहो रजस्तमः. श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति ता शृणु. सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयो अयं पुरुषो यो यश्रद्धः स एव सः. यजन्ते सात्विका देवान् यक्षर्कांक्षी राजसः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनः. अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनः दम्भा अहंकार संयुक्तः कामरागबलान्वितः कर्षयन्तः शरीरस्थं भूतग्रामचेतसः मां चैवान्तः शरीरस्थं तान् विद्धासुरनिश्चयान्. आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु. आयुः सत्त्वबलारोग्य सुखप्रीति विवर्धनः रस्याः स्निग्धा स्थिरहृदयाः आहारः सात्विकप्रियः. कट्वान् लवणात्युष्णः तीक्ष्णरूक्षविदाहीनः आहारः राजसेष्टः दुःखशोकामयप्रदः. यातयामं गतरसं भूतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं
भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्ट व्यवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विधिराजसम् विधिहीनमसृष्टान्नं हीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाग्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमान् पूजार्थं तपोडम्बेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसम् उदाहृतम् दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलमुद्देश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतं वज्ञातं तत्तामसम् उदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्माद्योमित्युदाहत्य यज्ञदानतपः क्रियः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिना तदित्यभिसन्धाय फलं यज्ञतपः क्रियः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावेश्च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्यैवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तत्पं कृतं च यत् असदिच्युतते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः समाप्तः। हरे कृष्ण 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 हरे हरे राम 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 हरे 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 राम राम हरे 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 राम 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 हरे कृष्ण कृष्ण हरे राम कृष्ण हरे 18th chapter, Radha Suresh Mataji. Can you please unmute? Radha Suresh Mataji, can you please unmute? படிக்குமா மேடம்? நான் படி. ஓம் ஸ்ரீ பரமாத்மனே நமः. ஸ்ரீமத் பகவத் கீதா
अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्रागोस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्रागुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव भावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहादस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी स त्यागीध्य विधीयते। अनिष्टम् इष्टमिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथक् विधं विविधाश्च पृथक् चेष्टाः। दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिः यत्कर्म प्रारभते नरः। न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सदि कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृत बुद्धित्वात् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुण भेदतः। प्रोच्यते गुणसंख्याने यथावत् शृणु तान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं। यत्तु कृष्णवते कस्मिन् कार्ये सक्तमहैतुकम् अधत्वार्थवतल्पं च तद्धाम समुदाहृतं। नियतं सङ्गरहितं
विहितम् अरागद्वेषः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामस उच्यते मुक्तसङ्गो न संवादी धृत्युत्साहसमन्वितः सिद्ध्य सिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सुः लुब्धो हिंसात्महो शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्त प्राकृतस्तब्धः षडो नैष्कृति कोलसः विषादी दीर्घ शूद्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयो भये बन्धं मोक्षं च या वेति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्यायया धारयते मनः प्राणेन्द्रिय क्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया धर्म कामार्थान् धृत्या धारयतेऽर्जुन प्रसंगेन फलं कांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृतिः सा पार्थ तामसी सुखं द्विधानि द्विविधं शृणु मे भरतर्षभ अभ्यासात् रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजं विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोगनमात्मनः निद्रालस्य प्रमोदोत्थं तद्धामसमुथा न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात्रिभिर्गुणैः ब्राह्मण क्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमोधमस्तवश्चौषं शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजं कृषिकौ गौरस्य वाणिज्यं वैश्यकर्म
स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्ति भूतानां येन सर्वमिदं ततं स्वकर्मणाथमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्म स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भागि दोषेण धूमेनाग्निरिवावृताः आसक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनादि गच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो युधस्य च विविक्तसेवी लघ्वाशी यतवाक्काय मानसग ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितग अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामपि जानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसाद तवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्त्वेन कर्मणा कर्तुं नेच्छसि यन्मोगात् करिष्यस्य शोभितत् ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयग शृणु मे परमं वचग इष्टोऽसि मे धृतमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तग मद्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्म परित्यज्य
मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचग इदं तेन तपस्काय न भक्ताय गताचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्य सूयते य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः न च तस्मा मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अद्येष्यते च इमं धर्म्यं संवाद मावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावानन सूयश्च शृण्वादपि यो नरः सोऽभिमुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोघः स्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युत स्थितितोऽस्मि गतसन्देह करिष्ये वचनं तव सञ्चय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम श्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुः तच्च संस्मृत्य रूपमद्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीति मतिर्मम तच्च संस्मृत्य रूपमद्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीति मतिर्ममः तच्च संस्मृत्य रूपमद्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिः ध्रुवानीति मतिर्ममः ओम तत्सदिति श्री महाभारते शतसागस्सर्यं संहितायां वयासिक्यां भीष्म पर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः सर्वधर्मान् परित्यज्य Hare Krishna, dear devotees. On behalf of ISKCON Radha Govinda Temple, Mangaluru, I thank all the reciters for their wonderful seva to Krishna on this Papamochana Ekadashi day. I also thank all the devotees and Rajita Mataji and Amrita Mataji for their sevas. It's my Those who want to pleasure. recite Thank for the next Ekadashi, please leave your chapter numbers
phone number, and your name in the chat box. Amrita Mataji has already left a message. You can indicate the choice of your chapter. Shobha Maya Mataji will review and then she will confirm you via message. So if you give the number, it's not that chapter will be allotted because there will be many people asking for the same chapter. So Shobha Mataji will review and then she will send you a confirmation. So now let us all chant Hare Krishna 3 times for all our spiritual progress. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Krishna, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Rama, Rama Rama, Hare Rama, Rama Rama, Hare Hare Krishna, Krishna Krishna, Hare Hare. Rama Hare Rama, Rama Rama Hare Hare. Maybe Hare Krishna. I thank you all once again. Hare Krishna. And it's a very auspicious day. So those who want to contribute can contribute. You can contact Shobha Maya Mataji or ISKCON Temple or the website and then donate. Okay. Hare Krishna. Hare Krishna. Thank you, Prabhuji. Thank you, Mataji. Thank you, Prabhuji. Sorry, I did not thank you.